बहनों और भाइयों, जय श्री कृष्ण, हरे कृष्ण, राधे राधे। मैं हरिश्चंद्र ठक्कर, आज आपका होस्ट। आप सभी को मेरा प्यार भरा प्रणाम। आज गीता जयंती के पावन पर्व पर 4 साल से हमारा जो यह इंटरनेशनल ऑनलाइन रिसाइटेशन ऑफ भगवत गीता जी का प्रोग्राम चल रहा है, उसमें इस साल 2024 में आपका हार्दिक स्वागत है। करीबन 60 लोगों ने गूगल फॉर्म भरे हैं, जिसमें से 41 लोगों ने अपना वीडियो भेजा है। वीडियो भेजना वह एक कंपलसरी बात होती है हमारी ये इवेंट में पार्टिसिपेट करने के लिए, भाग लेने के लिए। अब देखते हैं कितने लोग लाइव कंपटीशन में अपना परिचय देते हैं, अपनी जो स्किल है वह दिखाते हैं। तो आइए अब हम शुरू करते हैं गीता जी की कोई एक अध्याय की कंपटीशन, पठन की कंपटीशन। हरिओम। मैं दानिया पारेख आज 12वां अध्याय का पठन करने वाली हूँ। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मामतः। ये त्वक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽटिकतरस्तेषाम् अव्यक्ता सप्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यैनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्। जय श्री कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमन् धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः।
कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी योर्न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथग्वादाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः। अब शुरू करो। जय श्री कृष्ण। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्री भगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरं निर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियेमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधत्स्व मयि बुद्धिर्निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न स। ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथग् बालाः
प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। करो। जय श्री कृष्ण। माय नेम इज पहल वडेरा। आज मैं 16 अध्याय बोलने वाली हूँ भगवद गीता का। ओम नमो भगवते वासुदेवाय। अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस् त्याग शान्तिरपैशुनं दया भूतेष्वलोलुप्त्वं मार्दवं वीरचापलम् तेजश्चमाधृतिशोच अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव। हाँ, नमस्ते, मेरा नाम निष्कर समीर मजेठिया है। आज मैं 16वां अध्याय भगवद गीता का पठन करूंगा। अभयं सत्त्व संशुद्धि ज्ञान योग व्यवस्थितः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यम अक्रोधस् त्याग शान्तिरपैशुनं दया भूतेष्वलोलुप्त्वं मार्दवं रीरचापलम् तेजस्वमाधुति शौचं मद्रोहानातिमानिता भवन्ति सम्पदं दैवीम् अभिजातोऽसि भारत दम्भो दर्पोऽभिमानश्च क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबद्धायासुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तारश्प्रोक्त आसुर पार्थ मे शृणु प्रवृत्ति च निवृत्ति च जनाना विदुरासुरा न शौचनापि चाचारो न सत्येषु विद्यते असत्यम् अपतिष्ठन्ते जगद आहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टि अवष्टभ्यं नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहगृहीत्वसन्दग्रान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयै च प्रलयात्मा उपाश्रिताः कामोपभोगपरमा एतावदति निश्चिता आशापाशरतैर्बद्ध कामक्रोधपरायणाः इहन्ते कामभोगार्थ अन्यायेनार्थसञ्जयात् इदमद्य मया। शुरू करो। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलं मदशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्वचोर्ध्वं प्रसुतास्तस्य शाखाः गुणः प्रवृद्धा विषयप्रवाला अधश्चमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके
न रूपमस्ये न तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनौ सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं परिमार्गितव्यं यस्मिन् न गन्ता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुताः पुराणी निर्माणमोहाजितसङ्गदोषः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वै विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिष्ठानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्तरामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शेन च रसनं घ्राणमेव च मम नाम दृष्टि ॐ श्री परमात्मने नमः अथ पञ्चमोऽध्यायः श्रीभगवानुवाच सन्न्यासं कर्मणां अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यास कर्मयोगश्च निःश्रेयसकरौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते येऽस नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथग्बाला प्रवदन्ति न पण्डिताः एकमप्यस्ति सम्यक् उभयोर्विन्दते फलम् यत् सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। જય શ્રી કૃષ્ણ. મારું નામ અનાયા છે. આજે હું 15મો અધ્યાય બોલવાનું છું. ઓમ શ્રી પરમાત્મને નમઃ. અત પંચદશોऽધ્યાયः. શ્રી ભગવાન ઉવાચ ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनौ सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा तत्पदमव्ययं तत् न तद्भास्यते सूर्य न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरै यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः
गृहीत्वैतानि संयाति वायुर्गन्धनिवासात् श्रोत्रैचक्षुस्पर्शनै च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि गुञ्जानं वा गुणान्वितं विमूढानां पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्ति चेतसः यदादित्यगतं तेज जगद्भासयते खिलम्। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्य शाखाः गुणा प्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनौ सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्यात् विनिवृत्तकामाः त्वन्दे विमुक्ता सुखदुःख। ओके, શરૂ કરો બેન. નમસ્તે, મારું નામ હેમલતા શાહ છે અને હું વડોદરાથી છું. ઓમ શ્રી પરમાત્મને નમઃ. શ્રીમદ ભગવદ્ ગીતા અથ પંચદશોऽધ્યાય. શ્રી ભગવાનુવાચ ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुर्व्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्च ऊर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलानेनुसन्ततानि कर्मानुबन्धिनी मनुष्यलोकम् न रूपमस्ये तथोपलभ्यते नान्तो न चाद्रेण च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढ मूलं गसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयं तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसृता पुराणी निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वे विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययन्तत् न तद्भाष्यते सूर्यो न शशाङ्को न पावक यदा गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनं मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रान्तीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धनिवासयात्। परमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवान् उवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखा गुणा प्रवृद्धा विषय प्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चार्धिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं
असङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय त्वमेव त्वमेव चाद्यं पुरुषं प्रपद्ये यत्त प्रवृत्ति प्रसुता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गर्जन्त्यमूढा पदमव्ययन्तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूत सनातन मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयान् पुसेव। जय श्री कृष्ण। वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेष्वलो लुप्त्वम् मार्दवं ह्रीरचापलम् तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदन् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतस्तर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुरः न शौचन्नापि चाचारो न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् एतान् दृष्टिम। हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमच्चिन्तै च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देह ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेश्य शितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि न मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्
अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदपि शक्योऽसि कर्तुं मध्योगमाश्रितः सर्वकर्म हाँ सर। हरिओम, जय श्री कृष्ण। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविद् अधशोध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवाला अधस्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चार्धेन च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदतः परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै। Come on, start it. हरि ओम। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधशोधं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवाला अधस्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येत ततोपलभ्यते नान्तो न चादेन च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशास्त्रेण दृढेन चित्वा ततो पदतो परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मे नित्या विनिरुक्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्तमूढा पदमव्ययं तत् न तत् भासयते सूर्यो न शशाङ्को न पावकः यत् गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशु जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्याय। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्तावं पर्युपासते ये चाक्षरमवक्तं तेषा के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो ये मानं नित्ययुक्ता उपासते श्रद्धया पर्युपेतास्ते मे युक्ता तमामताम्। ये त्वक्षरनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कुटस्थलं ध्रुवं सन्निमेनेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेयं सर्वभूतहिते रताम्। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम्
अव्यक्ता हि गति दुःखं देहवदी भर्वाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्तमत्परम् अनन्यनेव योगेन मां ध्यायन्त उपासते तेषामं समुदत्ता मृत्युसंसारसागरात् भवामि न चिरा। जय श्री कृष्ण। जय श्री कृष्ण। शुरू करें बेटा अपना गान, अपना रिसाइटेशन। આજે હું અર્થષોડશોધ્યાય મતલબ ભગવદ્ ગીતાનો 16મો અધ્યાય પેશ કરવાનો છું. શ્રી ભગવાન વાચ અભયમ સત્ય સંશુદ્ધિર્જ્ઞાન યોગ્ય વ્યવસ્થિતિ દાનમ દમશ્ચેયસ્ય સ્વાધ્યાયસ્તપ આર્જવમ અહિંસા સત્યમ ક્રોધ ત્યાગ શાંતિરપૈશુનમ दया भूतेषु लुप्तं मार्दं ईर्चापलं तेजस्माधृते शोचं मद्रोहो नातिमानिता भवन्ति सम्पदं देवीम् अभिजातोऽस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधपारुष्यमेव च अज्ञानं च तस्य पार्थ सम्पदमासुरीं देवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मासु च सम्पदं देवीम् अभिजातोऽसि पाण्डव बहुभूत सर्वलोकेऽस्मिन् दैवासुर एव च दैवो विस्तरश्च प्रोक्त आसुर पार्थ मे शृणु प्रवृत्ति च निवृत्ति च जनान विदुरासुरा न शोचनापि चाचारो न सत्यं तेषु विद्यति असत्यम् अप्रतिष्ठन्ते ते जगदारोहणीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानल्पबुद्धयः। हरे पीठ कृष्णा। जय श्री हरे कृष्णा। कृष्ण। जय श्री कृष्ण मैं बेटा। आज भगवद गीता के 16वें अध्याय का पठन करूंगी। ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनम् दया भूतेष्वलो लुप्तम् मार्दवम् विरचापलम् तेजश्चमाधृतिश्चोचम् मद्रोहो नातिमानिता भवन्ति सम्पदम् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदम् दैवीम् अभिजातोऽसि पाण्डव दैवभूत सर्गोलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्ति च निवृत्ति च जनान विदुरासुराः न शौचन्नापि चाचारो न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतम् किमन्यत् कामहेतुकम् एतां दृष्टिमवष्टभ्यम् नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयै च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतां वदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसंजयान् इदमद्यं मया लब्धम् प्रापस्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् अस्तु
हसौ मया हतश्चत्रुः हनिष्ये चापरानपि। हरे कृष्ण। मैं युग पटेल कक्षा 9वीं से श्रीमद् भगवद गीता 12 अध्याय भक्ति योग आपके समक्ष प्रस्तुत करता हूँ। अर्जुन उवाच एवं सतत युक्ता ये भक्ता स्वं पर्युपासते ये चाप्य क्षणमव्यक्तं तेषां के योगवित्तमाः। श्री भगवान उवाच मय्यावेश्य मनो ये मा नित्ययुक्त उपासते श्रद्धया पर्युपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यं व्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियः ग्रामं सर्वत्र सम्बुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहितरताः। क्लेशोऽधिकतरस्ते क्षामव्यक्ता सक्त चेतसां अव्यक्तः हि गतिर्दुःखं देहवद्भिः वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मा ध्यायन्त उपासते तेषामहं समृद्धः। हरे कृष्णा। ओम श्री परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम योग। श्री भगवान उवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालः। अधश्च मूलानि अनुसन्ततानि अनुबन्धीनि मनुष्यलोके। रूपमस्येतथोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तमाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गे गच्छन्त्यमूढा पद्मव्ययम् तत्। न तद्भास्यते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्ति योग। जोर से बोलो बेटा। अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेता ते मे युक्ततमा मता। ये त्वक्षरमनिर्देश्यम् पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं ते अवद्भिर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषां मैं समुद्धृता मृत्युसंसारसागरात् भवामि न जरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदर्श मयि बुद्धिं निवेशय निवसिष्यसि मय्येव
अत ऊर्ध्वं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मम चाप्तुं धनञ्जय अभ्यासेभ्य। जय श्री कृष्ण सर। मेरा नाम साची बत्ती से है। ततः द्वादशोऽध्यायः अर्जुनवाच एवं सततयुक्त से ये भक्तास्त्वाय पर्युपासते ये चाप्यक्ष्य रणमयव्यक्त्या तेषां के योग्यवितर्मः। श्री भगवानुवाच मय्यावेशे मनो ये मन् नित्ययुक्त्या उपासते श्रवृत्याः पयोपेतास्ते मे युक्त्यात्ममताः ये त्वाक्षरन् रमन् निर्देश्यमहव्यक्त्य परुपासते। जय श्री कृष्ण कब सर. जय श्री I कृष्ण am बेटा। myself Dhyanil Thakur from Bharatiya Vidya Bhavan JIPCL Academy. द्वादश अध्याय भक्ति योग. अर्जुन उवाच एवं सतियुक्ता ये भक्तस्व पर्युपासते ये यापक्ष्मव्यक्तः तेषा के योगवित्मः. मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धा पर्युपासते मे युक्तमा मताः ये त्वक्षरमन्दिरनिर्देश व्यक्तः पर्युपासते सर्वत्र गमचिन्तः च पुच्छतमञ्चल ध्रुवमः सन्ति यमेन्द्रनिन्द्र सर्वत्र संभुञ्जीयम्. गुड जय मॉर्निंग। श्री कृष्ण। भगवत गीता के अध्याय 10 का श्लोक 8वां। मैं अहं सर्वस्य प्रभुः मतः सर्वप्रवर्तते अहं सर्वस्य प्रभुः मतः सर्वप्रवर्तते इति मत्वा भजन्ते माबुधा भावस निविता। अर्जुन उवाच अत्केन प्रयुक्तोऽयं पाप चरिति पुरुषम् अनिश्चरपति वार्ष्णेय बदलादिदेव। हरि ओम वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश्च प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं य निवृत्तिं च जना न विदुरासुरः न शौचनापि चाचारो न सत्यन्तेषु विद्यते। प्रथम अध्याय बोलू છું. हाँ। वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं वन्दे जगद्गुरुम्. प्रथम अध्याय. धृतराष्ट्र उवाच
धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवाकीनं युधं दुर्वाधनस्तदा आचार्यमुपसंमराजा वचनं ब्रह्मितः। पश्चेतां पाण्डुपुत्राणाम् आचार्यं महति चमुं युधां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटस्व द्वपदस्व महारथः दृष्टकेतु स्वेकीतानः कसीराजस्व वीर्यवान् पुरुजित् कुन्तिभोजस्व सैब्दस्व नरपुण्डव युधामन्यु विक्रान्त उत्तमोजास्व वीर्यवान् सौभद्रो द्रौपदेयास्व सर्व एव महारथ। अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थतान् ब्रवीमि। भवान् भीष्मस्व कर्णस्व कृपस्व समितिञ्जयः अश्वत्थामा विकर्णस्व सौमदत्तिस्तथैव च। ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं केषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते सद्वया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यै च कूटस्थमजलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवेशय